बुद्ध पूजा। वर्णगन्ध गुणोपेतम् एतं कुसुमसन्ततिं पूजयामि मुनिन्दस्स सिरिपादसरोरुहे। पूजेमि बुद्धं कुसुमेन नेनं पुण्येन मेतेन लभामि मोक्षं। पुष्पं मिलायति यथा इदं मे कायो तथा याति विनाशभावं। घनसारपदीतेन दीपेन तमधंसिना तिलोकदीपसम्बुद्धं पूजयामि तमोनुदं। सुगन्धिकायवदनम् अनन्तगुणगन्धिना सुगन्धिनाह गन्धेन पूजयामि तथागतं। बुद्धं धम्मं च संघं सुगततनुभवा धातुयो धातुगभ्ये। लङ्काय जम्बुदीपे तिदसपुरवरे नागलोके चथूपे। सब्बे बुद्धस्स बिम्बे सकलदशदिशे केसलोमादिधातुवन्दे। सब्बेपि बुद्धं दशबलतनुजं बोधिचेतियं नमामि। वन्दामि चेतियं सब्ब सब्बठाणे सुपतिठितं। शारीरिकधातु महाबोधि बुद्धरूपं सकलं सदा।